मोजिल्ला फायरफॉक्स इंटरफेस टूलबार्स च इत्यस्मिन् स्पोकेन ट्यूटोरियल मध्ये स्वागतम्। पाठेऽस्मिन् पठामः फायरफॉक्स इंटरफेस टूलबार्स च। पाठेऽस्मिन् वयं फायरफॉक्स संस्करणं 7.0 उबुन्तु संस्करणं 10.04 च उपयुञ्ज्महे। इदानीं फायरफॉक्स इंटरफेस अवलोकयामः। फायरफॉक्स इत्यस्य बहूनि वैशिष्ट्यानि सन्ति यानि आधुनिकगवेषके स्युः। मोजिल्ला फायरफॉक्स इत्यस्य परिणामकरीत्या उपयोगः कथम् इति पठितुम् एतस्य प्रत्येकं वैशिष्ट्यं ज्ञातव्यम्। मोजिल्ला फायरफॉक्स इंटरफेस 6 विभागेषु विभक्तुं शक्यते। ते च मेनु बार, नेविगेशन टूलबार, बुकमार्क्स बार, साइड बार, स्टेटस बार, कंटेंट एरिया च। एतेषु प्रत्येकं पश्यतु, जानातु च तस्य किं कार्यम् इति। फाइल मेनु नुदतु, ततः न्यू विंडो नुदतु। नूतन गवाक्षः उद्भवति। केचन जनाः लघ्वाकारकं लेख्यं पठितुं कष्टम् अनुभवन्ति, अतः झूम इन च नुदित्वा पर्णं बृहदाकारकं कुर्मः। अथवा भवान् Ctrl++ नुदितुं शक्नोति। अनेन लेख्यं बृहत् भवेत्। मोजिल्ला फायरफॉक्स इत्यस्य भवान् कतमं संस्करणम् उपयुञ्जानः अस्ति इति ज्ञातुं हेल्प अबाउट फायरफॉक्स च नुदतु। उत्सर्गेण फायरफॉक्स मुखपृष्ठं दर्शयेत्। किन्तु भवता इष्टं जालपर्णं मुखपृष्ठत्वेन स्थापयितुं एडिट प्रेफरेन्सेस् च नुदतु। विंडोज उपयोक्तारः कृपया टूल्स् ऑप्शन्स् च नुदेयुः। जनरल टैब मध्ये होम पेज फील्ड नुदतु। अपि च www.yahoo.com अथवा भवता इष्टं किमपि जालपर्णं टङ्कयतु। अधुना फायरफॉक्स प्रेफरेन्सेस् गवाक्षं पिधातुम् अधस्तनदक्षिणकोणे क्लोज़ पिञ्जं नुदतु। जालपर्णस्थान् विशिष्टशब्दान् अन्वेष्टुं भवान् एडिट मेनु उपयोक्तुं शक्नोति। सङ्केतस्थले टङ्कयतु www.google.com इति। एडिट फाइण्ड च नुदतु। गवेषके गवाक्षस्य अधः लघु टूलबार आविर्भवति। लेखनपिटके शब्दं टङ्कयतु गुजराती इति। भवान् निरीक्षते यत् गुजराती इति शब्दः प्रकाशितः भवति। जालपर्णे महतः लेख्यस्य पठनसमये इयं चेष्टा बहु उपयुक्ता। एतत् पिदधामः। यथा नाम सूचयति, नेविगेशन टूलबार भवन्तम् अन्तर्जाले सञ्चरितुम् उपकरोति। नेविगेशन बार इत्युक्ते लेखनपिटकः अस्ति यस्मिन् भवान् इष्टस्य जालपर्णस्य सङ्केतं टङ्कयति। इदं URL बार, एड्रेस बार वा उच्यते। URL इत्यत्र नुदतु, अपि च पूर्वतनसङ्केतम् उच्छिनत्तु। अधुना टङ्कयतु www.google.com इति। एंटर कीलं नुदतु। भवान् अधुना गूगल मुखपृष्ठे भविष्यति। बैक एरो चित्रकस्य नोदनेन भवान् पुनः तत् पर्णं प्रति गच्छेत् यत्र भवान् पूर्वम् आसीत्। फॉरवर्ड एरो नुदित्वा गूगल मुखपृष्ठं प्रति पुनः गच्छतु। URL बार इत्यस्य दक्षिणे गृहाकारकस्य चित्रकम् अस्ति। पिञ्जः असौ कस्माच्चित् अपि जालपर्णात् भवन्तम् औत्सर्गिक मुखपृष्ठं प्रति नयेत्। एतत् उपयुक्तम् अस्ति यदा भवान् विशिष्टजालपुटतः सर्च इंजिन तः वा गवेषयन् भवति। होम पेज पिञ्जं नुदामः। स्मरतु, अस्माभिः मुखपृष्ठं पूर्वं www.yahoo.com इति एवं परिवर्तितम् आसीत्। परिणामतः होम पेज पिञ्जस्य नोदनम् अस्मान् याहू मुखपृष्ठं प्रति नयति। अधुना बुकमार्क्स बार पश्यामः। वारं वारम् उपयुज्यमानेषु पर्णेषु सञ्चरितुं बुकमार्क्स भवतः साहाय्यं करोति। URL बार मध्ये टङ्कयतु www.gmail.com। पर्णे अवारोपिते सति स्टार चिह्नं नुदतु यत् URL बार इत्यस्य दक्षिणे अस्ति। भवान् पश्यति यत् चिह्नं पीतवर्णे परिवर्तते। पुनः तत् चिह्नं नुदतु। संवादपिटकः उद्भवति। फोल्डर ड्रॉप डाउन मेनुतः बुकमार्क्स टूलबार चिनोतु। निरीक्षतां यत् जीमेल बुकमार्क अधुना बुकमार्क्स टूलबार मध्ये समाविष्टम्। होम पेज चित्रकं नुदित्वा याहू मुखपृष्ठं प्रति गच्छतु। जीमेल बुकमार्क नुदतु। अनेन भवान् जीमेल लॉगिन पर्णं प्रति गच्छेत्। वारं वारम् उपयुज्यमानानि पर्णानि द्रष्टुं बुकमार्क्स उपयोक्तुं शक्यते, किन्तु न इष्यते यत् तद् मुखपृष्ठत्वेन भवेत्। अग्रे वयं साइड बार विषयकं पठामः। व्यू साइड बार च नुदतु, ततः च हिस्टरी नुदतु।
भवान् पश्यति यत् वामतः बार् मध्ये पर्यायत्रयमस्ति टुडे, येस्टर्डे, ओल्डर देन्, 6 months च। दृश्यमानः पर्यायः तत् सङ्गणकस्थ फायरफॉक्स इत्यस्य उपयोगस्य अन्तरालम् अवलम्बन्ते। अधिकं चिह्नं नुदतु यत् टुडे चित्रकस्य पार्श्वे अस्ति। मेनु बृहत् भवति। गूगल लिंक चित्वा गूगल मुखपृष्ठं प्रति पुनः गच्छेम। पश्यतु पुनः तदेव जालपुटं प्रति गमनं कियत् सरलं किल, यत् पूर्वं सम्पर्कितम् आसीत्। अपि च साइड बार इत्यस्य स्वस्य सर्च फंक्शन अस्ति। अन्वेषणपिटके इष्टस्य जालपुटस्य नाम टङ्कयितुं शक्यं। हिस्टरी द्वारा तत् शोधनस्य आरम्भः भवेत्। अन्वेषणपिटके टङ्कयतु गूगल इति। प्रथमपरिणामतः गूगल मुखपृष्ठम् उद्भवति। भवान् साइड बार गोपयितुं शक्नोति। तन्निमित्तं नुदतु लघु X यत् साइड बार इत्यस्य उपरितनदक्षिणकोणे अस्ति। अग्रे पश्यामः स्टेटस बार किं करोति इति। स्टेटस बार इति जालगवेषकस्य अधस्तनं किञ्चित् स्थानमस्ति यत् आरोप्यमाणस्य जालपुटस्य स्थितिं दर्शयति। URL बार प्रति गच्छतु, टङ्कयतु च www.wired.com, एंटर कीलं नुदतु। स्टेटस बार शीघ्रं पश्यतु, तत् आरोप्यमाणस्य जालपर्णस्य स्थितिं दर्शयति। विशिष्टं जालपुटं किमर्थं न आरोपितं भवति इति ज्ञातुं स्टेटस बार भवतः साहाय्यं कर्तुं शक्नोति, यथा द टाइम इट मे टेक टु लोड। अन्ते कंटेंट एरिया पश्यामः। इदमेव तत् यत्र भवान् जालपर्णस्य सामग्रीं पश्यन् अस्ति। अत्र इदं ट्यूटोरियल समाप्यते। पाठेऽस्मिन् अस्माभिः पठितं संक्षेपेण फायरफॉक्स इंटरफेस, टूलबार्स च। व्यापकपरीक्षा www.spoken-tutorial.org इति एवं मुखपृष्ठं करोतु। तस्मिन् सञ्चरतु च। ततः ब्राउजर्स हिस्टरी फंक्शन उपयुज्य याहू जालपुटं प्रति गच्छतु। अधस्तनसंधाने उपलब्धं चलच्चित्रं पश्यतु। इदं स्पोकन ट्यूटोरियल प्रकल्पं संक्षेपयति। यदि भवत्सविधे उत्तमं बैंडविड्थ नास्ति तर्हि अवारोप्य तद् द्रष्टुं शक्यम्। स्पोकन ट्यूटोरियल गणः स्पोकन ट्यूटोरियल्स् उपयुज्य कार्यशालाः आयोजयति। ऑनलाइन परीक्षाम् उत्तीर्णेभ्यः प्रमाणपत्रम् अपि ददाति। कृपया अधिकज्ञानार्थं contact@spoken-tutorial.org सम्पर्कं करोतु। स्पोकन ट्यूटोरियल इति टॉक टू अ टीचर प्रकल्पभागः। असौ नेशनल मिशन ऑन एजुकेशन थ्रू ICT MHRD भारतसर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानं spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठ अनुवादकर्त्री इयं घाग नन्दिनी IIT मुम्बईतः आपृच्छते। भवतः दर्शनार्थं सम्पर्कार्थं च धन्यवादाः।